दक्षिणाजने शरदृतौ तुलामासे शुक्लपक्षे द्वितीयायां उपदतो भासरः भासरस्थो हिन्दुवासरयुक्तायां शुभनक्षत्रद्वयोगसमेर्मलहेलभाग्यविशेषेण अत्यत्रिभूङ्करणाय अम्बिकात्मने श्रीश्वरीश्वरस्वान् आलयत्य सकलदोषपरिकारस्थले सकलव्याधिनाशपूर्वकं क्षिप्रारोग्यावाप्तम् अभवत्परिकारपूर्वकम् आयुरभिवृद्धिसिद्धर्थं जगजन्मणि पूर्वजन्मणि जन्मजन्मान्तरेषु सकलपापदोषरोहनिवर्तर्थम् आसन्त्रासवंसा अभिवृद्धिसिद्धर्थं सर्वेषां आयु आरोग्य ऐश्वर्य अभिवृद्धिसिद्धर्थं इष्टकामनासिद्धर्थं राधद्वारि सर्वकार्यका आनुकूल्यदासिद्धर्थम् आसन्त्रासवंसा अभिवृद्धिसिद्धर्थं गीर्तदेवतायाः कुलदेवतायाः पारम्पर्यदेवतायाः परिपूर्णगणार्थसिद्धर्थं भारद्वाजगोत्रोद्भवस्य अङ्कूरी सरस्वतीनामान् ब्रह्मक्षत्राय मकरराशोद्धातायाः विष्णुगोत्रोद्भवस्य उमाशङ्करमाङ्गढानामान् रुक्मीरक्षत्रुत्राशुभराशुधातस्य नरम्भोजागोत्रोद्भवस्य कुन्तं श्रीनिवासनामाङ्गस्य पुरन्धूरक्षत्रुत्राय कर्कटकरासुधातस्य ेच्छर्वागोत्रोद्भवस्यानमिचन्द्रभागोनामस्वाधीनक्षत्रुक्तायाम्बलानोत्सुजातस्य गुरुराज आचार्यनामाङ्गस्य उत्तराषाढनक्षत्रुक्ताय मकरराशुजातस्य बावणकृष्णगोत्रोद्भवस्य किमभिन्दूनामाङ्गस्य रुक्मिणीनक्षत्रुक्तायां शमरासुजातस्य कौर्मिण्यगोत्रोद्भवस्य विजयम्भानामाङ्गस्य आश्लेषानक्षत्रुक्तायां कर्कटकरासुजातस्य काश्यपगोत्रोद्भवस्य अश्विनीनामाङ्गस्य रविणीनक्षत्रुक्ताय मेघरासुजातस्य नान्गोल्यगोत्रोद्भवस्य रेगड्डीराजतीकरणीनामाङ्गस्य तुलारोचुजातस्य परातरगोत्रोद्भवस्य भवन् राशरनामाङ्गस्य क्षिपिनागणगिरीनामाङ्गस्य आनन्दभागोनामाङ्गस्य अध्रवक्षत्रुक्तायां कुम्भरासुजातस्य कौण्डिन्यगोत्रोद्भवस्य धनवति लक्ष्मीनाग सुकन्यानामाङ्गस्य अष्टानक्षत्रुक्तायां कन्यारासुजातायाः कौण्डिन्यगोत्रोद्भवस्य सुन्दरायुनामाङ्गस्य कौण्डिन्यगोत्रोद्भवस्य अजयलक्ष्मीनामाङ्गस्य कौण्डिन्यगोत्रोद्भवस्य अष्टानक्षत्रुक्तायां कन्यारासुजातस्य मीवासनामाङ्गस्य कौण्डिन्यगोत्रोद्भवस्य दमयन्तीनामाङ्गस्य कौण्डिन्यगोत्रोद्भवस्य मानस्वी शङ्करां शिम्फेनामाङ्गस्य मकरक्षत्रुक्तायां शङ्करासुजातस्य देवी सरोजनीनामाङ्गस्य यत्रोत्रोद्भवस्य शतभषट्चत्रुक्तायां कुम्भरासुजातस्य माधवधर्माणामाङ्गस्यादिवहोदकुम्भानां बन्धुवर्गाणां क्षेमत्यधैर्यनीयविधि आयु आरोग्य ऐश्वर्याभिवृद्धिस्तर्थं दिट्टकामनासिद्धर्थं राजद्भारे सर्वकारिका अनुकूलतासिद्धर्थं स्कन्दशक्ति पुण्यदिनेः द्वितीयदिन महाद्येकाद्यक्ष्यन्तम् अर्चनाम् अद्य करिष्ये अभोपद्रश्याभोम् शान्तं पद्माधनस्तं तन्निरोगुणं पञ्चभक्तं त्रिनेत्रम् स्थूलं बद्धं जगद्भं प्रथमीयं तव्यभागे वहन्तम् नानुं पाठं जगद्भागे नानालङ्कारयुक्तं स्फटिकटिर्भं पार्वतीशं नमामि शिवाय नमः। नमस्ते रुद्रमन्नघोधेषे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः। जाते ज्योतिपदमहा शिवं बभूमधे नमः। என்ன சிவா
Yeah.
पूजां समर्पयामि सिद्धिविनायक स्वामिने नमः।
Anum Paranum Durvatya Aranum Desam Chavadiyum Shiva Yogam Dikruvene Ayyenam Dikurula Niyantamandri Kriye Rindriyantakunda Arimai Ulla Vattam Peye Arim Arimutanda Chintane Vatne Ta Ye Manai Manane Ye Ye Ko Vatmai Kurihan dan hujan hujan yang hibur, cuma jangan.